वेदैः सर्वाणि कर्माण्यफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरण्यानि नैष्कर्म्यमीश मा भूद्वेदै निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्गं चेदवाप्तं तदति खलु भवत्यर्पये चित्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिभूतैः नित्यं वर्यां सपर्यां विदधति विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्रास्त्वत्कथादिश्रवणविरहिता आसतां ते दयार्हा त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो द्रुप्ता विद्याविजात्यैः किमु न विदधते तादृशं मा कृधा माम् पापोऽयं कृष्णरामेत्य विलपति निजं गूहितुं दुश्चरित्रम् निर्लज्जस्याश्च वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्थं बुधान्ते निन्दत्युच्चैर्हसन्ति त्वयि निहितमतिंस्तादृशं मा कृधा माम् श्वेतच्छायं कृते त्वां मुनिवरवपुषं पीनयन्ते तपोभिः त्रेतायां श्रुश्रुवाद्यं कितमरुणतनं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैर्विरसदरिगदं द्वापरे श्यामलाङ्गम् नीलं सङ्कीर्तनाद्यैः कलिसमये मानुषा त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैरशिरदनचिरात् त्वत्प्रसादं भजन्ते जातास्त्रेता कृतादावपि हि किल कलौ सम्भवं कामयन्ते दैवात्तत्रैव जातान् विषयविषरसैर्मा विभो वञ्चयास्मान् भक्तास्तावत्कलौ शुर्रमिरभुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णीमनु किल कृतमालां च पुण्यां प्रतीकीम् हामामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्रसं त्वयि आशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निसेवाम् दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राग्महीक्षित् परीक्षित् हन्तुं व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदे गुणांशात् त्वत्सेवाद्यासु सिद्धेद सदिह न तथा त्वत्परे चैष भीरो यत्त्व प्रागेव रोगादिभिरपहरते तत्र हा शिक्षयैनम् गंगा गीता च गायत्र्यपि चतुरसिका गोपिका चंदनं तते कालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्यज्ञान्यपि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिदधुरुषयस्तेषु मां सज्जयेथा देवर्षीणां पितॄणामपि न पुनः शृणुहि किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतस्सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्ने पापोत्थतापान् पवनपुरपतेरुन्धि भक्तिं प्रणीयाः।